श्रीमान् न्यायो नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्ष सहस्रपात् आवर्तनो निवृत्तात्मा अच्युत प्रतिद प्राण प्राणदो वासवानुजः अपा सर्वलक्षण लक्षण्यो लक्ष्मी हिरण्यगर्भशत्रुघ्नो मुक्तात्मा सर्वज्ञो ध्यानमुत्तमम् सुहृदः सुमतः सूक्ष्मः सुघोषः सुपदः मनोहरो जितक्रोधो वीरबाहुर्विदारणः स्वापनः स्ववशमकृतः वत्सलो वत्सलो वत्सैरत्नगर्भो नरेश्वरः धर्मकृद्धर्मेन्द्रो भूरिदक्षिणः सोमवो मृतमः सोमः पुरुजिः पुरुषोत्तमः विनयो जय सत्यसन्धो दाशारः सात्वदाम्पतिः जीवो विनयता साक्षी मुकुन्दो भृतविक्रमः